एवं विशुद्धं एकं समयं भगवा सावत्येयं विहरति जेतवने अनाथपिण्डिकास आरामि अथ को अन्यत्रा देवता अभिकण्ठाय रत्या अभिकण्ठवाना केवलकपं जेतवनामोपासितवा येन भगवतेनुपशंखमि उपशंखमित्वा भगवन्तम् अभिवादित्वा एकमन्तं तिताको सा देवता भगवन्तं गताय अर्जवासि बहुदेव मनुषाच चिन्तयुम् आकङ्कमानासोत्तानम् ब्रूहि मङ्गलमुत्तमम् असेवना च बालानम् पण्डितानां च सेवना पूजा च पूजनीयानम् एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च पुम्बे च कतपुण्यता अर्थसमापनिधि च एतं मङ्गलमुत्तमम् बाहुसचं च सिप्पं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम् मातापितु उपत्तानं पुत्रदारससङ्गहो अनाकुला च कामन्ता एतं मङ्गलमुत्तमम् दानं च धर्मचर्या च नाटकानां च सङ्गमो अनवाज्यानि कामानि एतं मङ्गलमुत्तमम् आरतिविरति पापमजपाना च संयमो अपमादो च दम्मेषु एतं मङ्गलमुत्तमम् गारवो च निवातो च सन्तुति च कथं यता कालेन धर्मश्रवणम् एतं मङ्गलमुत्तमम् कान्ति च शोवचासता समनानां च दासनम् कालेन धर्मसाक्षात्कारः एतं मङ्गलम्
तपो च ब्रह्मचर्यांच आर्यसाच्चान दासनम् निर्वाण सच्च क्रियाच एतं मंगलमुत्तमम् बुद्धस लोकदम्मेहि चित्तं यासन कम्पति अशोकं विरजं केमं एतं मंगलमुत्तमम् एतादिशानि कृतवान् सम्बद्धमपराजित सम्बद्ध सोऽतिं गच्छन्ति तं ते सम्मङ्गलमुत्तमम् यानि रभूतानि समागतानि भूमानि वा यानि वा अन्तलिक्ये सामेव भूतासु मनां भवन्तु अतोऽपि साक्षाच्च शृण्वन्तु भाषितम् तस्मै भूतानि समित्त सम्वि मित्तं करोत मानुष्यापजाय दिवा च रतो च हरन्ति बलिं तस्मै निरक्षत अप्रमत्ता यां किञ्चिवित्तं मिरवाहुरं वा सागेषु वायं रतनं पनीतम् ननु सममत्ति तथागतेन इदं विबुन्दे रतनं पनीतम् एतेन साच्चेन स्वात्ते होतु कायं विरगं ममतं पनीतं यदां जगा साक्यमुनि समाहितो न तेन दम्मेन समत्ति किञ्चि इदं विदं मे रतनं पनीतम् एतेन सच्चेन स्वाद्य होतु यां बुन्दसेतो परिवन्नये शुचिं समाधिनानन्तरिकन्यमाहु समाधिना तेन समो न विञ्जति इदं विदं मे रतनं पनीतम् एतेन सच्चेन स्वाद्य होतु पुङ्गलार्थशतं प्रसत्ता चतारेतानि युगानि हन्ति ते दक्षिणेयासु गतस्य श्रावका एतेषु दिनानि महाफलानि
dampi sangge ratanam panitam mettena saccena svatti hotu. Yesu payutta manasa dalhena Sasanamhi Te patipatta amatam vigaya Lada munda nibbutim bunjamana Idam pisangi ratanam panitam Sacchena svatti hotu. Yatinda kilo patavinsito siya Chatu vivati viya sampakampiyo Tatupamam sappurisam vadami Arya Satchani Avijja Pasati Idam Pisangi Ratanam Panitam Etena Satchena Svatti Hotu Sahavasa dasana sampadaya Tayasa dhamma jahita bhavanti Sakaya ditti vichikiccha tancha Silabhatam vapiya datti kinchi Chatu apayehi ca vipamuttu Chachavitanani apamukattu Idam pisangi ratanam panitam Etena saccena svatti Hotu. Kinchapi sokamam karoti papakam kayena vacha udacittasava abhambo sottassa paticchadaya Bhambata ditta pada sautta Idam pisangi ratanam panitam Etena saccena svatti hotu Vanappagumbe yata pusitangi Gimhanamase patamasmin gimhi Tatupamam dhamma varammadesai Nibbanagamin paramam hitaya Idam vibhunde ratanam panitam Etena saccena svatti hotu Varo varannu varado varaharo Anuttaro dhamma varammadesai
idambe buddhi ratanam panitam etena sacchena suatti hotu kinam puranam navam natti sambhavam citta ayati ke bhavasmi te kina binja virul hikchanda nipanti dhira yatayam padipo idampe sangye ratanam panitam etena sacchena suatti hotu yani rabhutani samagatani bhumani vayani va antali Tathagatam deva manusa pujitam Buddham namassama suvatti hotu Yani rabhutani samagatani Tathagatam deva manusa pujitam Dhammam namassama suvatti hotu Yani rabhutani samagatani Tathagatam deva manusa pujitam Sangam namassama suvatti hotu